ॐ श्री सद्गुरुचरणकमलेभ्यो नमः। अथ श्री शिवध्यानम्। कण्ठे यस्य लसत्करालगरलम् गङ्गाजलं मस्तके वामाङ्गे गिरिराजराजतनया जाया भवानी सती नन्दी स्कन्दगनाधिराजसहित श्री विश्वनाथ प्रभु काशी मंदिर संस्थितौखिल गुरु ध्येयः सदा मंगलः। वन्दे देव उमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं यस्याङ्के च विभाति भूधरसुता देवापगामस्तके भाले बालविदुर्गले च गरलं यस्योरसि व्यालराट् सोऽयं भूतिविभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशङ्करः पातु माम्। शङ्खेन्द्वाभमतीव सुन्दरतनुं शार्दूलचर्माम्बरं कालव्यालकरालभूषणधरं गङ्गाशशाङ्कप्रियं काशीशं कलिकल्मषौघशमनं कल्याणकल्पद्रुमं नौमीड्यं गिरिजापतिं गुणनिधिं कन्दर्पहं शङ्करं मूलं धर्मतरोर्विवेकजलधेः पूर्णेन्दुमानन्ददम् वैराग्याम्बुजभास्करं ह्यगगन ध्वान्तापहं तापहं मोहाम्भोधरपूगपाटनविधौ श्वः शम्भवं शङ्करं वन्दे ब्रह्मकुलं कलङ्कशमनं श्रीरामभूपप्रियम्। प्रालेयामलबिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यङ्गमनङ्गदेहदहन ज्वालावलीलोचनं
ब्रह्मेन्द्राग्निमरुद्गणैस्तुतिपरैरभ्यर्चितं योगिभिर्वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् गौरं कुङ्कुमपिङ्गलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसत् संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलाललालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् कालाभ्रभ्रमराञ्जनाचलनिभं व्यावृत्तपिङ्गेक्षणम् खण्डेन्दुद्वयमिश्रितांशुदशन प्रोद्भिन्नदंष्ट्राङ्कुरम् सर्पप्रोतकपालशक्तिसकलम् व्याकीर्णसच्छेखरम् वन्दे दक्षिणमीश्वरस्य कुटिलम् भ्रूभङ्गरौद्रं मुखम् संवर्ताग्नितडे प्रतप्त कनक प्रस्पर्धितेजोरुणं गम्भीरस्मितनिःसृतोग्रदशनं प्रोद्भासिताम्राधरं बालेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगम् वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः व्यक्ताव्यक्तगुणोत्तरं सुवदनं षट्त्रिंशत्तत्त्वाधिकम् तस्मादुत्तरतत्त्वमक्षयमिति ध्येयं सदा योगिभिः वन्दे तामसवर्जितेन मनसा सूक्ष्मातिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापितेजोमयम् मन्दारमाला कलितालकायै कपालमालां कृतशेखरायै दिव्याम्बराय च दिगम्बराय नमः शिवाय च नमः शिवाय कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि।